Please like and subscribe to Nisha's Classics and press the bell icon. ॐ अथ श्रीराहुस्तोत्रप्रारम्भ। ॐ अस्य श्रीराहुस्तोत्रमहामन्त्रस्य वामदेव ऋषिः अनुष्टुप्छन्दः राहुर्देवता राहुप्रसादसिद्धर्थे जपे विनियोगः। काश्यप उवाच शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवं सर्वरोगप्रशमनं विषभीतिहरं परं सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः। राहुः सूर्यरिपुश्चैव विषज्वाली भयाननः सुधांशुवैरिषामात्मा विष्णुचक्राहितो बली भुजङ्गेशस्तीक्ष्णदंष्ट्रक्रूरकर्माग्रहाधिपः। द्वादशैतानि नामानि नित्यं यो नियतः पठेत् जप्त्वा तु प्रतिमां रम्यां सीसजामाशसु स्थितां नीलैर्गन्धाक्षतैः पुष्पैः भक्त्या सम्पूजयत्नतः विधिना वह्निमादाय दुर्वान्नाज्याहुतिक्रमात् तन्मन्त्रेणैव जुहुयाद्यावदष्टोत्तरं शतम् उक्त्वैवं भक्तिमान् राहुं प्रार्थयेत् गृहनायकम् सर्वापद्विनिवृत्त्यर्थं प्राञ्जलिप्रणतो नरः। राहो कराळवदन रविचन्द्रभयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा सिंहिकासूतसूर्यारे सिद्धगन्धर्वपूजित सिंहवाहनमस्तुभ्यं सर्वान् रोगान् निवारय कृपाणफलकाहस्तत्रिशूलिन्वरदायक गरळातिगराळास्य गरान्मे नाशयाखिलान् स्वर्भानो सर्पवदन सुधाकर विमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे इति सम्प्रार्थितो राहु दुष्टस्थानगतोऽपि वा सुप्रीतो जायतो तस्य सर्वान् रोगान् विनाशयेत् विषान्न जायते भीति महारोगस्य का कथा सर्वान् कामान् वाप्नोति नष्टं राज्यमवाप्नुयात्। एवं पठेदनुदिनं स्तवराजमेतं मर्त्यप्रसन्नहृदयो विजितेन्द्रियो यः आरोग्यमायुरतुलं लभते सुपुत्रान् सर्वे ग्रहा विषमगासुरती प्रसन्नाः। इति राहुस्तोत्रं सम्पूर्णम्। अथ राहु पञ्चविंशतिनाम स्तोत्रम्। श्रीगणेशाय नमः। राहुर्दानवमन्त्री च सिंहिकाचित्तवन्दनः अर्धकायः सदा क्रोधी चन्द्रादित्यविमर्दनः रौद्रो रुद्रप्रियो दैत्यस्वरभानुर्भानुभीतिदः ग्रहराजस्सुधापायी राकातिथ्यभिलाषुकः कालदृष्टिकालरूपः श्रीकण्ठहृदयाश्रयः विधुन्तुदः संहिकेयो घोररूपो महाबलः ग्रहपीडाकरो दंष्ट्रीरक्तनेत्रो महोदरः पञ्चविंशतिनामानि स्मृत्वा राहुं सदा नरः यः पठेन्महति पीडा तस्य नश्यति केवलम् आरोग्यं पुत्रमतुलां श्रियं धान्यं पशुंस्तथा ददाति राहुस्तस्मै य पठते स्तोत्रमुत्तमं सततं पठते यस्तु जीवेद्वर्षशतं नरः। इति श्रीस्कन्दपुराणे राहु पञ्चविंशतिनाम स्तोत्रं सम्पूर्णम्। ॐ अथ श्रीराहु अष्टोत्तरशतनाम स्तोत्रम्। अथ राहु बीजमन्त्र। ॐ भ्रौं भ्रीं भ्रौं सः राहवे नमः। शृणुनामानि राहोश्च संहिकेयो विधुन्तुदः सुरशत्रुस्तमश्चैव फणिगार्ग्यायनस्तथा सुरागुर्निलजीमूत सङ्काशश्च चतुर्भुजः खड्गखेटकधारी च वरदायकहस्तकः शूलायुधो मेघवर्णः कृष्णध्वजपताकावान् दक्षिणाशामुखरतः तीक्ष्णदंष्ट्रधराय च शूर्पाकारासनस्थश्च गोमेदाभरणप्रियः माशप्रियः कश्यपर्षी नन्दनो भुजगेश्वरः उल्कापातयिताशूली निधिपः कृष्णसर्पराट् विषज्वलाव्रतास्योर्धशरीरोजाद्यसम्प्रदाः रविन्दुभीकरश्छाया स्वरूपी कठिनाङ्गकः
द्विषश्चक्रच्छेदकोऽथ करालास्यो भयङ्करः क्रूरकर्मातमो रूपः श्यामात्मा नीललोहितः किरीटी नीलवसन शनिसामन्तवर्त्मगः चाण्डालवर्णोऽथाश्वर्क्ष भवोमेषभवस्तथा शनिवत्फलदः शूरोपसव्यगतिरेव च उपरागकरः सूर्य हिमांशुश्च नीलपुष्पविहारश्च ग्रहश्रेष्ठोऽष्टमग्रः कबन्धमात्रदेहश्च यातु धानकुलोद्भवः गोविन्दवरपात्रं च देवजातिप्रविष्टकः क्रूरो घोरशनेर्मित्रं शुक्रमित्रमगोचरः माने गङ्गास्नानदाता स्वग्रहे प्रबलाढ्यकः सद्ग्रहेऽन्यबलध्रच्चतुर्थे मात्रनाशकः चन्द्रयुक्ते तु चण्डाल जन्मसूचक एव तु जन्मसिंहे राज्यदाता महाकायस्तथैव च जन्मकर्ता विधुरिपु मत्तको ज्ञानदश्च सः जन्मकन्या राज्यदाता जन्महानिद एव च नवमे पितृहन्ता च पञ्चमे शोकदायकः द्यूने कळत्रहन्ता च सप्तमे कलहप्रदः षष्ठे तु वित्तदाता च चतुर्थे वैरदायकः नवमे पापदाता च दशमे शोकदायकः आदौ यशप्रदाता च अन्ते वैरप्रदायकः कालात्मा गोचराचारो धने चास्य ककुत्प्रदः पञ्चमे धीषणाशृङ्गद् स्वरभानुर्बली तथा महासौख्यप्रदायी च चन्द्रवैरी च शाश्वतः सुरशत्रुपापग्रह शाम्भवः पूज्यकस्तथा पाटिरपूरणश्चाथ पैठिनसकुलोद्भवः दीर्घकृष्णो तनुर्विष्णु नेत्रारिर्देवदानवौ भक्तरक्षो राहुमूर्तिः सर्वाभीष्टफलप्रदः एतद्राहुग्रहस्योक्तं नाम्नामष्टोत्तरं शतं श्रद्धया यो जपेन्नित्यं मुच्यते सर्वसङ्कटात् सर्वसम्पत्करस्तस्य राहुरिष्टप्रदायकः इति राहु अष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्।